मुदाकरात् मोदगम् सदा विमुक्ति साधगम् कलादरावदंसकम् विलासिलोकरक्षकम् अनायकैकनायकम् विलासिलोपरक्षकम् नदासुपासनाशकम् नमामितं विनायकम्। नदे नरादिभीकरं नवोदिदार्कभास्वरं नमस्सुरारिनिर्जरं नदादिखापदुत्तरं सुरीश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तसमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्ततैतकुञ्जरं तरेदरोदरं वरं परिभवक्षमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यजस्करं मनस्करं नमस्करं नमस्करोमि भास्वरम्। अकिञ्जनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्ववन्नन्दनं सुरारिकर्मसर्वणम् प्रभञ्जनाशमीशनं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं निदान्तकान्ददन्तकान्तमन्दकान्तमात्मजम् अचिन्त्यरूपमन्दहीन मन्दराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्।